CIET NCERT द्वारा प्रस्तुतम् अस्ति अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। 24 पृष्ठः। तृतीयः पाठः। सुभाषितरसं पीत्वा जीवनं सफलं कुरु। अस्मिन् पृष्ठे उपरितः दक्षिणकोणे एकं QR कोड् अस्ति। QR कोड् मध्ये पाठस्य विषये अतिरिक्तसामग्रीं प्राप्तुं शक्नुमः। अत्र गृहस्य दृश्यमस्ति। अत्र एका वृद्धा अस्ति। एका बालिका उत्थाय तिष्ठति। अस्मिन् पृष्ठे गृहस्य दृश्यम् अस्ति। अत्र एका वृद्धा अस्ति। एका बालिका अपि च अस्ति। दृश्ये बालिका स्वपितामही सह वार्तालापं करोति। रिपीट। सा वृद्धा पितामही। रिपीट। सा वृद्धा बालिकायाः पितामही अस्ति। दृश्ये बालिका स्वपितामही सह वार्तालापं करोति। पितामही च बालिकां नीतिकथाः पठितुं प्रेरयति। अत्र 4 चित्राणि सन्ति। प्रथमचित्रे बालिका स्वपितामहीं पृच्छति। पितामही एकां नूतनां कथां कथयतु। वृद्धा वदति, वत्से, त्वं प्रतिदिनं तु कथां शृणोषि, अद्य नीतिश्लोकान् शृणु। पितामही वदति, आम्, नीतिश्लोकाः। नीतिश्लोकाः नाम सुभाषितानि। बालिका पुनः पृच्छति, किं नाम सुभाषितानि? पितामही वदति, सुष्ठु भाषितानि इति सुभाषितानि, अर्थात् शोभनानि वचनानि तानि सर्वदा जनानां हिताय भवन्ति। अत्र द्वितीयचित्रे बालिका विस्मयेन पृच्छति। इदानीं तृतीयचित्रे बालिका जिज्ञासया पृच्छति, सुभाषितपठनेन कः लाभः? वृद्धा वदति, सुभाषितपठनेन आदर्शमानवजीवन निर्माणाय प्रेरणा प्राप्यते। मानवजीवनस्य सुखाय समृद्धये च सुभाषितानां पठनस्य आवश्यकता अस्ति। यः सुभाषितानि पठित्वा कार्यक्षेत्रे तस्य ज्ञानस्य प्रयोगं करोति, सः बहून् लाभान् प्राप्नोति। इदानीं चतुर्थचित्रे बालिका हर्षेण वदति, अहो सुन्दरं! यदि एवं तर्हि अहं नूनं सुभाषितानि पठिष्यामि। पितामही वदति, सुभाषितानि स्वकर्तव्यस्य अकर्तव्यस्य च विषये स्पष्टतया मार्गदर्शनं कुर्वन्ति। अतः सर्वे अवश्यं सुभाषितानि पठन्तु। तानि पठित्वा सर्वे जीवनस्य रहस्यम् अवगच्छन्तु। जीवनं सुखमयं च कुर्वन्तु। पृष्ठसङ्ख्या 25। अस्मिन् पृष्ठे बालचित्राणि दृश्यन्ते। अत्र 3 चित्राणि सन्ति। प्रथमचित्रे उपरि भागे एकः सिंहः वनमध्यभागे स्थितः सन्तोषेण हसति। तस्य समीपे एकः गजः विराजते। सः विशालः स्थूलशरीरः च दृश्यते। तयोः मध्ये एकः मूषकः भूमौ उपविष्टः अस्ति। द्वितीयदृश्ये वामभागे वृक्षे हरितपत्रयुक्ते वृक्षे एकः कृष्णवर्णः पक्षी उपविष्टः गीतं गायत इव दृश्यते। तृतीयदृश्ये दक्षिणभागे वृक्षे अन्यः पक्षी कपोतसदृशः अथवा काकः शाखायाम् उपविष्टः शान्तभावेन दृश्यते। अत्र एकः पीतपट्टिकायां श्लोकः अस्ति। प्रथमः श्लोकः, गायन्ति देवाः किल गीतकानि
धन्यास्तु ते भारतभूमिभागे स्वर्गापवर्गास्पदमार्गभूते भवन्ति भूयः पुरुषाः सुरत्वात्। पदच्छेदः। गायन्ति देवाः किल गीतकानि धन्याः तु ते भारतभूमिभागे स्वर्गापवर्गास्पद मार्गभूते भवन्ति भूयः पुरुषाः सुरत्वात्। अन्वयः। भारतभूमिभागे कोष्ठक मध्ये ये भवन्ति ते धन्याः इति देवाः गीतकानि गायन्ति किल। स्वर्गापवर्गास्पद मार्गभूते कोष्ठक मध्ये भारतभूमिभागे तु कोष्ठक मध्ये देवाः सुरत्वात् भूयः पुरुषाः कोष्ठक मध्ये भवन्ति। भावार्थः। ये मानवाः अस्यां भारतभूमौ जन्म प्राप्नुवन्ति ते धन्याः इति भारतभूमेः गुणगानं देवाः कुर्वन्ति। अतः वयं सर्वे भारतीयाः भाग्यशालिनः स्मः। धर्म अर्थ काम मोक्षादि प्राप्तये मार्गभूते अस्मिन् भूखण्डे देवाः अपि देवत्वं विहाय मनुष्यरूपेण जन्मग्रहणार्थम् अभिलषन्ति। द्वितीयः श्लोकः। गुणी गुणं वेत्ति न वेत्ति निर्गुणः बली बलं वेत्ति न वेत्ति निर्बलः पिको वसन्तस्य गुणं न वायसः करी च सिंहस्य बलं न मूषकः। पदच्छेदः। गुणी गुणं वेत्ति न वेत्ति निर्गुणः बली बलं वेत्ति न वेत्ति निर्बलः पिकः वसन्तस्य गुणं न वायसः करी च सिंहस्य बलं न मूषकः। अन्वयः। गुणी गुणं वेत्ति निर्गुणः कोष्ठक मध्ये गुणं न वेत्ति बली बलं वेत्ति निर्बलः कोष्ठक मध्ये बलं न वेत्ति वेत्ति वायसः कोष्ठक मध्ये वसन्तस्य गुणं न कोष्ठक मध्ये वेत्ति करी च सिंहस्य बलं कोष्ठक मध्ये वेत्ति मूषकः कोष्ठक मध्ये सिंहस्य बलं न वेत्ति। भावार्थः। गुणवान् जनः अन्येषां सद्गुणान् ज्ञातुं शक्नोति परन्तु गुणहीनः जनः अपरेषां सुगुणान् अवगन्तुं समर्थः न भवति। बलवान् जनः यथा अन्येषां बलं ज्ञातुं शक्नोति तथा बलरहितः जनः अन्येषां बलं ज्ञातुं न शक्नोति। पृष्ठसङ्ख्या 26। वसन्तकाले आगते पिकः वसन्तस्य गुणानुरूपं कुहूतानं करोति परन्तु काकः मधुरं गातुं न शक्नोति। गजः पशुराजसिंहस्य बलं जानाति किन्तु मूषकः तस्य बलं ज्ञातुं न पारयति। अतः योग्यः एव महत्त्वं ज्ञातुं समर्थो भवति न योग्यः। अत्र एकः श्लोकः अस्ति। श्लोकस्य संख्या 3। भवन्ति नम्रास्तरवः फलोद्गमैः नवाम्बुभिर्दूरविलम्बिनो घनाः अनुद्धताः सत्पुरुषाः समृद्धिभिः स्वभाव एवैष परोपकारिणां। पदच्छेदः। भवन्ति नम्राः तरवः फलोद्गमैः नवाम्बुभिः दूरविलम्बिनः घनाः अनुद्धताः सत्पुरुषाः समृद्धिभिः स्वभाव एव एषः परोपकारिणाम्। अन्वयः। तरवः फलोद्गमैः नम्राः भवन्ति घनाः नवाम्बुभिः दूरविलम्बिनः कोष्ठक मध्ये भवन्ति
भावार्थः सत्पुरुषाः समृद्धिभिः अनुद्धताः कोष्ठकमध्ये भवन्ति। परोपकारिणाम् एष एव स्वभावः। कोष्ठकमध्ये भवति। परिपूर्णः मेघः अवनतः भवन्ति। भूमिं प्रति आयान्ति, वृष्टिं च कुर्वन्ति। अस्मिन् पृष्ठे अधोभागे आम्रफलपूरितस्य वृक्षस्य चित्रमस्ति। वृक्षस्य उपरि कृष्णमेघखण्डाः वृष्टिसहिताः सन्ति। पृष्ठसङ्ख्या 27। अस्मिन् संसारे बहवः परोपकारिणः जनाः सन्ति। स्वसमृद्धिकाले ते औद्धत्यं न प्रकटयन्ति। ते सहृदयाः विनम्राः च सन्तः सदैव परोपकाराय यत्नशीलाः भवन्ति। ते परोपकारं व्रतरूपेण धारयन्ति। उक्तं च व्यासमहर्षिणा, परोपकारः पुण्याय पापाय परपीडनम्। अत्र एकः श्लोकः अस्ति। श्लोकस्य संख्या 4। यथा चतुर्भिः कनकं परीक्ष्यते निघर्षणछेदन तापताडनैः, तथा चतुर्भिः पुरुषः परीक्ष्यते कुलेन शीलेन गुणेन कर्मणा। पदच्छेदः। यथा चतुर्भिः कनकं परीक्ष्यते निघर्षण छेदन ताप ताडनैः, तथा चतुर्भिः पुरुषः परीक्ष्यते कुलेन शीलेन गुणेन कर्मणा। अन्वयः। यथा निघर्षण छेदन ताप ताडनैः चतुर्भिः कोष्ठकमध्ये उपायैः कनकं परीक्ष्यते, तथा कुलेन शीलेन गुणेन कर्मणा कोष्ठकमध्ये च चतुर्भिः पुरुषः परीक्ष्यते। भावार्थः। स्वर्णकारः सुवर्णस्य शुद्धताम् आकलयितुम् आदौ निकषप्रस्तरे निघर्षणं करोति। तदनन्तरं तस्य सुवर्णस्य कर्तनं करोति। ततः अग्निना दाहयति। अन्ते सुवर्णखण्डे प्रहारं करोति। एभिः चतुर्भिः प्रकारैः परीक्ष्य सुवर्णस्य पूर्णशुद्धतां ज्ञातुं शक्नोति। तथैव पुरुषः अपि चतुर्भिः उपायैः परीक्षणीयः। यथा कस्मिन् परिवारे अयं जनः जन्म अलभत, तस्य स्वभावः कीदृशः अस्ति, सः कीदृशैः गुणैः युक्तः अस्ति, पुनः सः केन कर्मणा सर्वत्र समादृतः भवति इति एषु निकषेषु परीक्ष्य एव तस्य व्यक्तित्वं ज्ञातुं शक्यते। अस्मिन् पृष्ठे एक स्वर्णकारस्य चित्रं दृश्यते। सः आभूषणनिर्माणं करोति। पृष्ठसङ्ख्या 28। अत्र एकः श्लोकः अस्ति। श्लोकस्य संख्या 5। 8 गुणाः पुरुषं दीपयन्ति, प्रज्ञा च कौल्यं च दमः श्रुतं च पराक्रमश्च बहुभाषिता च दानं यथाशक्ति कृतज्ञता च। पदच्छेदः। 8 गुणाः पुरुषं दीपयन्ति, प्रज्ञा च कौल्यं च दमः श्रुतं च पराक्रमः च अबहुभाषिता च दानं यथाशक्ति कृतज्ञता च। अन्वयः। प्रज्ञा कौल्यं दमः श्रुतं पराक्रमः अबहुभाषिता च यथाशक्ति दानं कृतज्ञता च कोष्ठकमध्ये इत्येते 8 गुणाः पुरुषं दीपयन्ति। भावार्थः। 8 गुणैः युक्तः मानवः सर्वदा समाजे सम्मानं प्राप्नोति। विशेषज्ञानं, कुलीनता, संयमः, वेदादीनां शास्त्राणां ज्ञानं, पराक्रमः,
अल्पभाषिता, सामर्थ्यानुसारं दानशीलता, कृतज्ञता च इति एते 8 गुणाः सन्ति। मानवः उत्तमगुणान् आश्रित्य सम्मानितः भवति। अतः उक्तं गुणवान् पूज्यते नरः। अत्र एकः श्लोकः अस्ति। श्लोकस्य संख्या 6। न सा सभा यत्र न सन्ति वृद्धाः, वृद्धा न ते ये न वदन्ति धर्मं, धर्मः स नो यत्र न सत्यमस्ति, सत्यं न तत् छलम् अभ्युपेति। पदच्छेदः। न सा सभा यत्र न सन्ति वृद्धाः, वृद्धाः न ते ये न वदन्ति धर्मं, धर्मः सः नो यत्र न सत्यम् अस्ति, सत्यं न तद् यद् छलम् अभ्युपैति। अन्वयः। सा सभा न कोष्टकमध्ये अस्ति यत्र वृद्धाः न सन्ति, ते वृद्धाः न कोष्टकमध्ये सन्ति, ये धर्मं न वदन्ति, स धर्मः न उ कोष्टकमध्ये अस्ति यत्र सत्यं न अस्ति, तत् सत्यं न कोष्टकमध्ये अस्ति यत् छलम् अभ्युपैति। भावार्थः। अस्मिन् संसारे विविधाः सभाः भवन्ति। सभासु जनसमागमः भवति, बहुभाषणं प्रचलति, तेन साफल्यं न भवति। वस्तुतः सा एव सभा सफला भवति यत्र वयोवृद्धाः ज्ञानवृद्धाः च जनाः भवेयुः। पुनरपि ते ज्ञानवृद्धाः धर्मविषये वदेयुः। धर्मसम्बद्धायां चर्चायां सत्यमेव वक्तव्यं, यत् सत्यं तथ्ययुक्तं भवेत्, न तु छलनायुक्तमिति। अस्मिन् पृष्ठे ग्रामस्य दृश्यमस्ति। अत्र केचन पुरुषाः काश्चन महिलाः च भूमौ उपविशन्ति। एकः पुरुषः उत्थाय वदति, एकः वृक्षः अस्ति। अस्मिन् पृष्ठे ग्रामस्य दृश्यम् अस्ति। अत्र अनेकानि वृक्षाणि सन्ति। अत्र केचन पुरुषाः काश्चन महिलाः च भूमौ उपविशन्ति। एकः पुरुषः उत्थाय वदति, अत्र 3 गृहाणि सन्ति। पृष्ठसङ्ख्या 29। अत्र एकः श्लोकः अस्ति। श्लोकस्य संख्या 7। दुर्जनेन समं सख्यं प्रीतिं चापि न कारयेत्, उष्णो दहति चाङ्गारः, शीतः कृष्णायते करम्। पदच्छेदः। दुर्जनेन समं सख्यं प्रीतिं च अपि न कारयेत्, उष्णः दहति च अंगारः, शीतः कृष्णायते करम्। अन्वयः। दुर्जनेन समं सख्यं प्रीतिं च अपि न कारयेत्, उष्णः अंगारः दहति, शीतः च करं कृष्णायते। भावार्थः। दुर्जनेन सह मैत्री न करणीया, यतो हि दुर्जनः विश्वासयोग्यः न भवति। दुर्जनेन सह बन्धुता प्रीतिः न करणीया, यतः तस्य दुर्जनस्य मुखे माधुर्यं परं हृदयकपटता भवति। अंगारः उष्णः भवति चेत् तापेन करं ज्वालयति। पुनः यदि सः अंगारः शीतलः अस्ति तदापि हस्तं मलिनं करोति। तथैव दुर्जनः सर्वदा एव अनिष्टं करोति, कारयति च। अतः विद्यया अलङ्कृतोऽपि दुर्जनः परिहर्तव्यः। 8. श्लोकः। यथा ह्येकेन चक्रेण न रथस्य गतिर्भवेत्, एवं पुरुषकारेण विना दैवं न सिद्ध्यति। पदच्छेदः। यथा
हि एकेन चक्रेण न रथस्य गतिः भवेत् एवं पुरुषकारेण विना दैवं न सिद्ध्यति। अन्वयः यथा हि एकेन चक्रेण रथस्य गतिः न भवेत् एवं पुरुषकारेण विना दैवं न सिद्ध्यति। भावार्थः रथस्य गतिः चक्रद्वयेन एव सम्यक् भवति। एकेन चक्रेण रथस्य गमनं न सम्भवेत्। रथस्य गतिः स्थगिता स्यात्। पुरुषार्थेन विना फलं न सिद्ध्यति। भाग्ये स्थितेऽपि उद्योगेन एव फलं लभ्यते। अत्र अनुभूयते यत् प्रयत्नः भाग्यं च मानवरथस्य द्वे चक्रे स्तः। उक्तमपि उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः। अस्मिन् पृष्ठे उपरितः दक्षिणभागे त्रयः पुरुषाः वार्तालापं कुर्वन्ति। वामभागे द्वौ पुरुषौ तिष्ठतः। एकः पुरुषः शान्तः दृश्यते, अन्यः क्रोधयुक्तः अस्ति। पृष्ठस्य अधो वामभागे अभियन्तायाः चित्रमस्ति। सः मशीनसुधारकार्यं करोति। दक्षिणभागे एकः वृक्षः अस्ति। तस्य अधः एकः चिन्तायुक्तः वृद्धः उपविशति। पृष्ठसङ्ख्या 30। अस्मिन् पृष्ठे 5 स्तम्भाः सन्ति। प्रथमस्तम्भस्य शीर्षकं शब्दः, द्वितीयस्तम्भः अर्थः, तृतीयस्तम्भः हिन्दी, चतुर्थस्तम्भः इंग्लिश, पञ्चमस्तम्भः मातृभाषया अर्थं लिखत। वयं शब्दार्थान् जानीमः। शब्दः शृङ्खलितम्, अर्थः अनुशासितं, हिंदी अनुशासित, इंग्लिश डिसिप्लिन्ड, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः गायन्ति, अर्थः गानं कुर्वन्ति, हिंदी गाते हैं, इंग्लिश सिंग, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः किल, अर्थः निश्चयेन, हिंदी निश्चय से, इंग्लिश विथ डिटर्मिनेशन, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः धन्याः, अर्थः प्रशंसिताः, हिंदी प्रशंसनीय, इंग्लिश प्रेज़वर्दी, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः अपवर्गः, अर्थः निर्माणं, हिंदी मोक्ष, इंग्लिश लिबरेशन, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः भूयः, अर्थः पुनः पुनः, हिंदी बार बार, इंग्लिश ओवर एंड ओवर अगेन, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः सुरत्वात्, अर्थः देवत्वात्, हिंदी देवत्व से, इंग्लिश फ्रॉम डिविनिटी, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः वेत्ति, अर्थः जानाति, हिंदी जानता है, इंग्लिश नोज, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः निर्गुणः, अर्थः गुणहीनः, हिंदी गुणरहित, इंग्लिश विदाउट वर्च्यू, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः बली, अर्थः बलवान, हिंदी बलशाली, इंग्लिश पावरफुल, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः निर्बलः, अर्थः बलरहितः, हिंदी बलहीन, इंग्लिश वीक, मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः पिकः, अर्थः कोकिलः, हिंदी कोयल,
इंग्लिश कुकू। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः वायसः, अर्थः काकः, हिंदी कौवा, इंग्लिश क्रो। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः करी, अर्थः गजः, हिंदी हाथी, इंग्लिश एलिफेंट। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः नम्राः, अर्थः अवनताः, हिंदी झुके हुए, इंग्लिश बेंट। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः तरवः, अर्थः पादपाः, हिंदी वृक्ष, इंग्लिश ट्रीज। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः फलोद्गमैः, अर्थः फलभारैः, हिंदी फलों के भार से, इंग्लिश विद वेट ऑफ फ्रूट्स। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः अम्बुभिः, अर्थः जलैः, हिंदी जल से भरे हुए, इंग्लिश फिल्ड विद वाटर। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः दूरविलम्बिनः, अर्थः दूरात् अधः अवनताः, हिंदी दूर से नीचे झुके हुए, इंग्लिश कम डाउन फ्रॉम अबव। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः घनाः, अर्थः मेघाः, हिंदी बादल, इंग्लिश क्लाउड्स। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः अनुद्धताः, अर्थः गर्वशून्याः, हिंदी अभिमान से रहित, इंग्लिश पोलाइट। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः सत्पुरुषाः, अर्थः सज्जनाः, हिंदी अच्छे लोग, इंग्लिश गुड पीपल। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः समृद्धिभिः, अर्थः प्रचुरैः धनैः, हिंदी बहुत धन से, इंग्लिश विद अबेंडेंस ऑफ वेल्थ। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः कनकम्, अर्थः सुवर्णम्, हिंदी सोना, इंग्लिश गोल्ड। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः परीक्ष्यते, अर्थः परीक्षितं भवति, हिंदी उसकी परीक्षा की जाती है, इंग्लिश इज टेस्टेड। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। पृष्ठ संख्या 31। शब्दः निघर्षणम्, अर्थः घर्षणम्, हिंदी घिसना, इंग्लिश रबिंग। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः छेदनम्, अर्थः कर्तनम्, हिंदी काटना, इंग्लिश कटिंग। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः ताडनैः, अर्थः प्रहारैः, हिंदी प्रहार के द्वारा, इंग्लिश बाय हिटिंग। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः कुलेन, अर्थः वंशेन, हिंदी कुल से, इंग्लिश बाय द फैमिली। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः शीलेन, अर्थः स्वभावेन, हिंदी स्वभाव से, इंग्लिश बाय नेचर। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः कर्मणा, अर्थः कार्येण, हिंदी कार्य से, इंग्लिश बाय वर्क। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः दीपयन्ती, अर्थः प्रकाशयन्ती, हिंदी प्रकाशित करते हैं, इंग्लिश इल्यूमिनेट। मातृभाषया अर्थं लिखत। रिक्तस्थानम्। शब्दः प्रज्ञा, अर्थः विशेष ज्ञानम्, हिंदी विशिष्ट बुद्धि, इंग्लिश
एक्स्ट्रा ऑर्डिनरी इंटेलिजेंस मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः कौल्यम् अर्थः कुलीनता हिंदी अच्छे कुल में जन्म इंग्लिश बर्थ इन अ गुड फैमिली मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः दमः अर्थः इंद्रिय संयमः हिंदी इंद्रियों का संयम इंग्लिश कंट्रोल ओवर सेंसेस मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः श्रुतम् अर्थः शास्त्रज्ञानम हिंदी शास्त्रों का ज्ञान इंग्लिश नॉलेज ऑफ स्क्रिप्चर्स मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः पराक्रमः अर्थः साहसः हिंदी वीरता इंग्लिश ब्रेवरी मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः अबहुभाषिता अर्थः मितभाषिता हिंदी कम और सार्थक बोलना इंग्लिश स्पीकिंग लेस बट मीनिंगफुली मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः छलम अर्थः कपटता हिंदी छलना इंग्लिश चीटिंग मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः अभ्युपैति अर्थः प्राप्नोति हिंदी प्राप्त करता है इंग्लिश एसोसिएट्स मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः दुर्जनेन अर्थः दुष्टजनेन हिंदी दुष्ट व्यक्ति से इंग्लिश विद विक्ड पीपल मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः समम अर्थः सह हिंदी साथ इंग्लिश विद मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः सख्यम अर्थः मैत्री हिंदी मित्रता इंग्लिश फ्रेंडशिप मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः दहति अर्थः ज्वलयति हिंदी जलाता है इंग्लिश बर्न्स मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः अंगारः अर्थः दग्धकाष्ठः हिंदी अंगारा इंग्लिश चारकोल मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः कृष्णायते अर्थः मलिनं करोति हिंदी काला करता है इंग्लिश ब्लैकेन्स मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः दैवम् अर्थः भाग्यम हिंदी भाग्य इंग्लिश लक मातृभाषया अर्थं लिखत रिक्तस्थानं शब्दः सिद्ध्यति अर्थः सिद्धं भवति हिंदी फलता है इंग्लिश फ्रूटफाइज मातृभाषया अर्थं लिखत रिक्तस्थानं पृष्ठ संख्या 32 अत्र एका मंजुषा अस्ति मंजुषायां लिखितम् अत्र इदम् अवधेयम् संस्कृतश्लोकेषु प्रतिपद्यं पादचतुष्टयमस्ति छन्दोबद्ध सस्वरगानशैली अपि अस्ति श्लोकेषु संधि समासयुक्तपदानि भवन्ति यथा नम्रास्तर्वः नम्राः धनतर्वः अभ्युपैति अभि धन उप धन एति अनुद्धताः न उद्धताः कोष्टक मध्ये न तत्पुरुष समासः यथाशक्ति शक्तिम् अनतिक्रम्य कोष्टक मध्ये अव्ययीभावः अभ्यासात् जायते सिद्धिः प्रथमः प्रश्नः पाठस्य आधारेण अधोलिखितानां प्रश्नानाम् उत्तराणि एकपदेन लिखत क गीतानि के गायन्ति रिक्तस्थानं ख कः बलं न वेत्ति रिक्तस्थानं ग कः वसन्तस्य गुणं वेत्ति रिक्तस्थानं घ मूषकः कस्य बलं न वेत्ति
रिक्तस्थानं गो फलोद्गमैः के नम्राः भवन्ति रिक्तस्थानं च केन समं सख्यं न करणीयं रिक्तस्थानं छ केन विना दैवं न सिद्ध्यति रिक्तस्थानं। द्वितीयः प्रश्नः पाठस्य आधारेण अधोलिखितानां प्रश्नानाम् उत्तराणि पूर्णवाक्येन लिखत। क तरवः कदा नम्राः भवन्ति रिक्तस्थानं ख समृद्धिभिः के अनुधत्ताः भवन्ति रिक्तस्थानं ग सत्पुरुषाणां स्वभावः कीदृशः भवति रिक्तस्थानं घ सत्यं कदा सत्यं न भवति रिक्तस्थानं ग दैवं कदा न सिद्ध्यति रिक्तस्थानं। तृतीयः प्रश्नः स्तम्भयोः मेलनं कुरुत। अत्र द्वौ स्तम्भौ स्तः पूर्वभागस्तम्भे लिखितं कोष्टकमध्ये उक्तिः गायन्ति देवाः किल गीतकानि गुणी गुणं वेत्ति भवन्ति नम्राः तरवः फलोद्गमैः यथा चतुर्भिः कनकं परीक्ष्यते अष्टौ गुणाः पुरुषं दीपयन्ति दुर्जनेन समं सख्यं न कारयेत् एकेन चक्रेण न रथस्य गतिः। दक्षिणभागस्तम्भे लिखितं कोष्टकमध्ये आ भावार्थः सत्पुरुषाणां स्वाभाविकी नम्रता सुवर्णं चतुर्भिः प्रकारैः परीक्ष्यते भारतभूमेः महात्म्ये वर्णनं सज्जनः एव गुणानां मर्मज्ञः प्रज्ञा दमः दानं कृतज्ञता इत्यादयः केवलं दैवं प्रयत्नं विना असिद्धम्। दुष्टसङ्गः उष्णाङ्गार सदृशः। चतुर्थः प्रश्नः अधः प्रदत्तमञ्जुषातः पदानि चित्वा रिक्तस्थानानि पूरयत। अत्र एका पीतपट्टिका अस्ति। पीतपट्टिकायां शब्दाः सन्ति फलोद्गमैः गुणं कृतज्ञता सिद्ध्यति श्रुतं शीलेन क गुणी रिक्तस्थानं वेत्ति न वेत्ति निर्गुणः ख भवन्ति नम्राः तरवः रिक्तस्थानं ग पुरुषः परीक्ष्यते कुलेन रिक्तस्थानं गुणेन कर्मणा घ गुणाः पुरुषं दीपयन्ति प्रज्ञा कौल्यं दमः रिक्तस्थानं ग दानं यथाशक्ति रिक्तस्थानं च एवं पुरुषकारेण विना दैवं न रिक्तस्थानं। पृष्ठसङ्ख्या 34। पञ्चमः प्रश्नः समुचितं विकल्पं चिनुत। अत्र एकस्य प्रश्नस्य कृते 4 विकल्पाः सन्ति। क गायन्ति देवाः किल गीतकानि इत्यस्य श्लोकस्य मुख्यविषयः कः विकल्पाः प्रथमः वसन्तस्य सौन्दर्यं द्वितीयः भारतभूमेः गौरवं तृतीयः कर्मणां फलं चतुर्थः दानस्य प्रभावः। ख गुणी गुणं वेत्ति रिपीट ख गुणी गुणं वेत्ति इत्यत्र कः गुणं न जानाति विकल्पाः प्रथमः गुणी द्वितीयः निर्गुणः तृतीयः पिकः चतुर्थः बली। ग पिको वसन्तस्य गुणं न वायसः इत्यस्य तात्पर्यं किम् विकल्पाः प्रथमः पिकः मधुरं गायति न वायसः द्वितीयः सुजना एव गुणं जानाति तृतीयः वायसः अपि सरसं गानं करोति चतुर्थः वसन्तः निर्गुणः अस्ति। घ भवन्ति नम्राः तरवः फलोद्गमैः इत्यस्य अर्थः कः विकल्पाः प्रथमः वृक्षाणां कठोरता द्वितीयः सत्पुरुषाणाम् उन्नतिः
तृतीयः फलयुक्ताः वृक्षाः नम्राः भवन्ति। चतुर्थः परोपकारिणां दुर्बलता। ग न सा सभा यत्र न सन्ति वृद्धाः इत्यत्र सभायाः महत्त्वं किम्? विकल्पाः। प्रथमः सभा मनोरञ्जनाय भवति। द्वितीयः सभा धनसम्पत्तिं प्रदातुं शक्नोति। तृतीयः धर्मोपदेशाय ज्ञानवृद्धाः जनाः आवश्यकाः। चतुर्थः सभा केवलं राज्यकार्यार्थं भवति। पृष्ठसङ्ख्या 35 च दुर्जनेन सह सख्यं किमर्थं न कार्यम्? विकल्पाः। प्रथमः सः मित्रं भवति। द्वितीयः सः धनं ददाति। तृतीयः सः शिक्षां ददाति। चतुर्थः सः उष्णाङ्गारवद् हानिकरः भवति। योग्यताविस्तरः। विष्णुपुराणम्। प्रसिद्धेषु 18 पुराणेषु विष्णुपुराणम् अन्यतमम्। अस्मिन् पुराणे प्रायेण 7,000,000 सन्ति। अत्र भगवतः विष्णोः तस्य च अवताराणां विषये वर्णितम्। भारतवर्षस्य गौरवविषये विष्णुपुराणम् अतीव प्रामाणिकं तथ्यं प्रकाशयति। महाभारतम्। संस्कृतसाहित्ये महाभारतम् इति इतिहासग्रन्थः पञ्चमवेदरूपेण स्वीकृतः। अस्मिन् ग्रन्थे लक्षाधिकाः श्लोकाः सन्ति। अतः शतसाहस्रीसंहिता इति अस्य अपरं नाम। महाभारते 18 पर्वाणि सन्ति। भर्तृहरिः। भर्तृहरिः संस्कृतकाव्यवाङ्मये महान् कविः अस्ति। नीतिशास्त्रविशारदस्य तस्य कृतयः नीतिशतकं, शृङ्गारशतकं, वैराग्यशतकं चेति भारतीयज्ञानपरम्परां पोषयन्ति। हितोपदेशः। पण्डितनारायणेन हितोपदेशः कथाग्रन्थः सङ्कलितः। ग्रन्थेऽस्मिन् विविधाः कथाः, नीतिश्लोकाः च सन्ति। हितोपदेशः चतुर्था विभक्तः। मित्रलाभः, सुहृद्भेदः, विग्रहः, सन्धिः। चाणक्यनीतिः। चाणक्यस्य नीतिश्लोकाः माणिक्यसदृशाः सन्ति। बालानां चरित्रनिर्माणाय आदर्शमानवजीवनप्रतिष्ठार्थं च आचार्यस्य चाणक्यस्य नीत्युपदेशाः अत्यन्तम् उपयोगिनः सन्ति। परियोजनाकार्यम्। प्रथमः प्रश्नः। अन्तर्जालात् पुस्तकेभ्यश्च 20 सुभाषितानां सङ्ग्रहं कुरुत। द्वितीयः किमपि नीतिवाक्यमधिकृत्य 5 वाक्यानि संस्कृतेन लिखत। तृतीयः पाठे आगतानि सुभाषितानि कण्ठस्थीकृत्य कक्षायां श्रावयत। इति तृतीयः पाठः समाप्तः। शृण्वन्तः आसन् अष्टकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः सरस्वतीमिश्रा, ध्वन्याङ्कनं मञ्जुकुमारी, निर्माणसहयोगः विनीतकुमार शर्मा, निर्देशनं तथा निर्माणं विमलेश चौधरी, एवं च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।